श्रीगणेशाय नमः। श्रीमहालक्ष्म्यै नमः। श्रीमहालक्ष्मी ललिता स्तोत्रम्। ध्यानम्। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवदात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी पाशाङ्कुशेक्षुकोदण्डा पद्ममालालसत्करा दृष्ट्वा तां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः तुष्टुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां। श्रीदेवा ऊचुः। जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे जय कल्याणनिलये जय सर्वकलात्मिके जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परमात्मिके जय नारायणि शान्ते जय श्रीललिते रमे जय श्री विजये देवीश्वरि श्रीदे जयर्धिदे। नमः सहस्रशीर्षायै सहस्राननलोचने नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते अणोरणुतरे लक्ष्मी महतोऽपि महीयसी अतलं ते स्मृतौ पादौ वितलं जानुनी तव रसातलं कटिस्ते च कुक्षिस्थे पृथिवी मता हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतं दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः मरुतस्तु तवोच्छ्वासा वाचस्ते श्रुतयो मताः क्रीडा ते लोकरचना सखा ते परमेश्वरः आहारस्ते सदानन्दो वासस्ते हृदयो हरेः दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव यमाश्च नियमाश्चापि करपादनखास्तव स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ प्राणायामस्तव श्वासो रसना ते सरस्वती महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः हृत्स्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशङ्करी नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः। सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः। या ससर्ज विराजं च ततोजं विष्णुमीश्वरं रुदं तथा सुराग्रयाश्च तस्यै लक्ष्म्यै नमो नमः। त्रिगुणायै निर्गुणायै हारिण्यै ते नमो नमः। यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः। वाग्विभूत्यै गुरुतन्वै महालक्ष्म्यै नमो नमः। कम्भरायै सर्वविद्याभरायै ते नमो नमः। जया ललिता पाञ्चाली रमा तन्वै नमो नमः। पद्मावती रमाहंसे सुगुणाज्ञा श्रियै नमः। नमः स्तुता प्रसन्नैवं छन्दयामास सद्वरैः। फलश्रुतिः। श्रीलक्ष्मी उवाच। स्तावका मे भविष्यन्ति श्रेयसो धर्मसंभृताः विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसम्पदः। पठनाच्छ्रवणादस्य शत्रुभीतिर्विनश्यति राजभीतिः कदनानि विनश्यन्ति न संशयः। भुक्तिं मुक्तिं भाग्यवृद्धिमुत्तमां च लभेन्नरः। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी जगन्माता जीवदात्री नारायणी परमेश्वरी व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी पाशाङ्कुशेक्षुकोदण्डा पद्ममालालसत्करा। दृष्ट्वा तां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्टुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां। श्रीदेवा ऊचुः। जय लक्ष्मी जगन्मातः जय लक्ष्मी परात्परे। जय कल्याणनिलये जय सर्वकलात्मिके। जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परमात्मिके। जय नारायणि शान्ते जय श्रीललिते रमे। जय श्री विजये देवीश्वरि श्रीदे जयर्धिदे। नमः सहस्रशीर्षायै सहस्राननलोचने। नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते। अणोरणुतरे लक्ष्मी महतोऽपि महीयसी। अतलं ते स्मृतौ पादौ वितलं जानुनी तव। रसातलं कटिस्ते च कुक्षिस्थे पृथिवी मता। हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतं। दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः। मरुतस्तु तवोच्छ्वासा वाचस्ते श्रुतयो मताः। क्रीडा ते लोकरचना सखा ते परमेश्वरः। आहारस्ते सदानन्दो वासस्ते हृदयो हरेः। दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते। शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते। धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव। यमाश्च नियमाश्चापि करपादनखास्तव। स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ। प्राणायामस्तव श्वासो रसना ते सरस्वती। महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव। आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः। हृत्स्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा। इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशङ्करी। नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः। सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः। या ससर्ज विराजं च ततोजं विष्णुमीश्वरं। रुदं तथा सुराग्रयाश्च तस्यै लक्ष्म्यै नमो नमः। त्रिगुणायै निर्गुणायै हारिण्यै ते नमो नमः। यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः। वाग्विभूत्यै गुरुतन्वै महालक्ष्म्यै नमो नमः। कम्भरायै सर्वविद्याभरायै ते नमो नमः। जया ललिता पाञ्चाली रमा तन्वै नमो नमः। पद्मावती रमाहंसे सुगुणाज्ञा श्रियै नमः। नमः स्तुता प्रसन्नैवं छन्दयामास सद्वरैः। फलश्रुतिः। श्रीलक्ष्मी उवाच। स्तावका मे भविष्यन्ति श्रीयशो धर्मसंभृताः। विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः। पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसम्पदः। पठनाच्छ्रवणादस्य शत्रुभीतिर्विनश्यति। राजभीतिः कदनानि विनश्यन्ति न संशयः। भुक्तिं मुक्तिं भाग्यवृद्धिमुत्तमां च लभेन्नरः। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी। जगन्माता जीवदात्री नारायणी परमेश्वरी। व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी। पाशाङ्कुशेक्षुकोदण्डपद्ममालालसत्करा। दृष्ट्वा तां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्टुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां। श्रीदेवा ऊचुः। जय लक्ष्मी जगन्मातः जय लक्ष्मी परात्परे। जय कल्याणनिलये जय सर्वकलात्मिके। जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परमात्मिके। जय नारायणि शान्ते जय श्रीललिते रमे। जय श्री विजये देवीश्वरि श्रीदे जयर्धिदे। नमः सहस्रशीर्षायै सहस्राननलोचने। नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते। अणोरणुतरे लक्ष्मी महतोऽपि महीयसी। अतलं ते स्मृतौ पादौ वितलं जानुनी तव। रसातलं कटिस्ते च कुक्षिस्थे पृथिवी मता। हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतम्। दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः। मरुतस्तु तवोच्छ्वासा वाचस्ते श्रुतयो मताः। क्रीडा ते लोकरचना सखा ते परमेश्वरः। आहारस्ते सदानन्दो वासस्ते हृदयो हरेः। दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते। शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते। धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव। यमाश्च नियमाश्चापि करपादनखास्तव। स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ। प्राणायामस्तव श्वासो रसना ते सरस्वती। महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव। आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः। हृत्स्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा। इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशङ्करी। नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः। सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः। या ससर्ज विराजं च ततोजं विष्णुमीश्वरं। रुदं तथा सुराग्रयाश्च तस्यै लक्ष्म्यै नमो नमः। त्रिगुणायै निर्गुणायै हारिण्यै ते नमो नमः। यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः। वाग्विभूत्यै गुरुतन्वै महालक्ष्म्यै नमो नमः। कम्भरायै सर्वविद्याभरायै ते नमो नमः। जया ललिता पाञ्चाली रमा तन्वै नमो नमः। पद्मावती रमाहंसे सुगुणाज्ञा श्रियै नमः। नमः स्तुता प्रसन्नैवं छन्दयामास सद्वरैः। फलश्रुतिः। श्रीलक्ष्मी उवाच। स्तावका मे भविष्यन्ति श्रीयशो धर्मसंभृताः। विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः। पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसम्पदः। पठनाच्छ्रवणादस्य शत्रुभीतिर्विनश्यति। राजभीतिः कदनानि विनश्यन्ति न संशयः। भुक्तिं मुक्तिं भाग्यवृद्धिमुत्तमां च लभेन्नरः। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी। जगन्माता जीवदात्री नारायणी परमेश्वरी। व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी। पाशाङ्कुशेक्षुकोदण्डपद्ममालालसत्करा। दृष्ट्वा तां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्टुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां। श्रीदेवा ऊचुः। जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे। जय कल्याणनिलये जय सर्वकलात्मिके। जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परमात्मिके। जय नारायणि शान्ते जय श्रीललिते रमे। जय श्री विजये देवीश्वरि श्रीदे जयर्धिदे। नमः सहस्रशीर्षायै सहस्राननलोचने। नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते। अणोरणुतरे लक्ष्मी महतोऽपि महीयसी। अतलं ते स्मृतौ पादौ वितलं जानुनी तव। रसातलं कटिस्ते च कुक्षिस्थे पृथिवी मता। हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतम्। दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः। मरुतस्तु तवोच्छ्वासा वाचस्ते श्रुतयो मताः। क्रीडा ते लोकरचना सखा ते परमेश्वरः। आहारस्ते सदानन्दो वासस्ते हृदयो हरेः। दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते। शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते। धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव। यमाश्च नियमाश्चापि करपादनखास्तव। स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ। प्राणायामस्तव श्वासो रसना ते सरस्वती। महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव। आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः। हृत्स्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा। इदानीं दृश्यसे ब्राह्मे नारायणी प्रियशङ्करी। नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः। सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः। या ससर्ज विराजञ्च ततोजं विष्णुमीश्वरं। रुदं तथा सुराग्रयाश्च तस्यै लक्ष्म्यै नमो नमः। त्रिगुणायै निर्गुणायै हारिण्यै ते नमो नमः। यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः। वाग्विभूत्यै गुरुतन्वै महालक्ष्म्यै नमो नमः। कम्भरायै सर्वविद्याभरायै ते नमो नमः। जया ललिता पाञ्चाली रमा तन्वै नमो नमः। पद्मावती रमा हंसे सुगुणाज्ञा श्रियै नमः। नमः स्तुता प्रसन्नैवं छन्दयामास सद्वरैः। फलश्रुतिः। श्रीलक्ष्मी उवाच। स्तावका मे भविष्यन्ति श्रेयसो धर्मसंभृताः। विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः। पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसम्पदः। पठनाच्छ्रवणादस्य शत्रुभीतिर्विनश्यति। राजभीतिः कदनानि विनश्यन्ति न संशयः। भुक्तिं मुक्तिं भाग्यवृद्धिमुत्तमां च लभेन्नरः। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी। जगन्माता जीवदात्री नारायणी परमेश्वरी। व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी। पाशाङ्कुशेक्षुकोदण्डपद्ममालालसत्करा। दृष्ट्वा तां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्टुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां। श्रीदेवा ऊचुः। जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे। जय कल्याणनिलये जय सर्वकलात्मिके। जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परमात्मिके। जय नारायणि शान्ते जय श्रीललिते रमे। जय श्री विजये देवीश्वरि श्रीदे जयर्धिदे। नमः सहस्रशीर्षायै सहस्राननलोचने। नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते। अणोरणुतरे लक्ष्मी महतोऽपि महीयसी। अतलं ते स्मृतौ पादौ वितलं जानुनी तव। रसातलं कटिस्ते च कुक्षिस्थे पृथिवी मता। हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतम्। दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः। मरुतस्तु तवोच्छ्वासा वाचस्ते श्रुतयो मताः। क्रीडा ते लोकरचना सखा ते परमेश्वरः। आहारस्ते सदानन्दो वासस्ते हृदयो हरेः। दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते। शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते। धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव। यमाश्च नियमाश्चापि करपादनखास्तव। स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ। प्राणायामस्तव श्वासो रसना ते सरस्वती। महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव। आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः। हृत्स्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा। इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशङ्करी। नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः। सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः। या ससर्ज विराजञ्च ततोजं विष्णुमीश्वरं। रुदं तथा सुराग्रयाश्च तस्यै लक्ष्म्यै नमो नमः। त्रिगुणायै निर्गुणायै हारिण्यै ते नमो नमः। यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः। वाग्विभूत्यै गुरुतन्वै महालक्ष्म्यै नमो नमः। कम्भरायै सर्वविद्याभरायै ते नमो नमः। जया ललिता पाञ्चाली रमा तन्वै नमो नमः। पद्मावती रमाहंसे सुगुणाज्ञा श्रियै नमः। नमः स्तुता प्रसन्नैवं छन्दयामास सद्वरैः। फलश्रुतिः। श्रीलक्ष्मी उवाच। स्तावका मे भविष्यन्ति श्रेयसो धर्मसंभृताः। विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः। पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसम्पदः। पठनाच्छ्रवणादस्य शत्रुभीतिर्विनश्यति। राजभीतिः कदनानि विनश्यन्ति न संशयः। भुक्तिं मुक्तिं भाग्यवृद्धिमुत्तमां च लभेन्नरः। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी। जगन्माता जीवदात्री नारायणी परमेश्वरी। व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी। पाशाङ्कुशेक्षुकोदण्डपद्ममालालसत्करा। दृष्ट्वा तां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्टुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां। श्रीदेवा ऊचुः। जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे। जय कल्याणनिलये जय सर्वकलात्मिके। जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परमात्मिके। जय नारायणि शान्ते जय श्रीललिते रमे। जय श्री विजये देवीश्वरि श्रीदे जयर्धिदे। नमः सहस्रशीर्षायै सहस्राननलोचने। नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते। अणोरणुतरे लक्ष्मी महतोऽपि महीयसी। अतलं ते स्मृतौ पादौ वितलं जानुनी तव। रसातलं कटिस्ते च कुक्षिस्थे पृथिवीमता। हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतम्। दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः। मरुतस्तु तवोच्छ्वासा वाचस्ते श्रुतयो मताः। क्रीडा ते लोकरचना सखा ते परमेश्वरः। आहारस्ते सदानन्दो वासस्ते हृदयो हरेः। दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते। शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते। धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव। यमाश्च नियमाश्चापि करपादनखास्तव। स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ। प्राणायामस्तव श्वासो रसना ते सरस्वती। महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव। आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः। हृत्स्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा। इदानीं दृश्यसे ब्राह्मे नारायणी प्रियशङ्करी। नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः। सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः। या ससर्ज विराजञ्च ततोजं विष्णुमीश्वरं रुदं तथा सुराग्रयाश्च तस्यै लक्ष्म्यै नमो नमः। त्रिगुणायै निर्गुणायै हारिण्यै ते नमो नमः। यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः। वाग्विभूत्यै गुरुतन्वै महालक्ष्म्यै नमो नमः। कम्भरायै सर्वविद्याभरायै ते नमो नमः। जया ललिता पाञ्चाली रमा तन्वै नमो नमः। पद्मावती रमाहंसे सुगुणाज्ञा श्रियै नमः। नमः स्तुता प्रसन्नैवं छन्दयामास सद्वरैः। फलश्रुतिः। श्रीलक्ष्मी उवाच। स्तावका मे भविष्यन्ति श्रेयसो धर्मसंभृताः। विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः। पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसम्पदः। पठनाच्छ्रवणादस्य शत्रुभीतिर्विनश्यति। राजभीतिः कदनानि विनश्यन्ति न संशयः। भुक्तिं मुक्तिं भाग्यवृद्धिमुत्तमां च लभेन्नरः। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी। जगन्माता जीवदात्री नारायणी परमेश्वरी। व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी। पाशाङ्कुशेक्षुकोदण्डपद्ममालालसत्करा। दृष्ट्वा तां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्टुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां। श्रीदेवा ऊचुः। जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे। जय कल्याणनिलये जय सर्वकलात्मिके। जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परमात्मिके। जय नारायणि शान्ते जय श्रीललिते रमे। जय श्री विजये देवीश्वरि श्रीदे जयर्धिदे। नमः सहस्रशीर्षायै सहस्राननलोचने। नमः सहस्रहस्ताब्जपादपङ्कजशोभिते। अणोरणुतरे लक्ष्मी महतोऽपि महीयसी। अतलं ते स्मृतौ पादौ वितलं जानुनी तव। रसातलं कटिस्ते च कुक्षिस्थे पृथिवीमता। हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतम्। दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः। मरुतस्तु तवोच्छ्वासा वाचस्ते श्रुतयो मताः। क्रीडा ते लोकरचना सखा ते परमेश्वरः। आहारस्ते सदानन्दो वासस्ते हृदयो हरेः। दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते। शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते। धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव। यमाश्च नियमाश्चापि करपादनखास्तव। स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ। प्राणायामस्तव श्वासो रसना ते सरस्वती। महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव। आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः। हृत्स्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा। इदानीं दृश्यसे ब्राह्मे नारायणी प्रियशङ्करी। नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः। सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः। या ससर्ज विराजञ्च ततोजं विष्णुमीश्वरं। रुदं तथा सुराग्रयाश्च तस्यै लक्ष्म्यै नमो नमः। त्रिगुणायै निर्गुणायै हारिण्यै ते नमो नमः। यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः। वाग्विभूत्यै गुरुतन्वै महालक्ष्म्यै नमो नमः। कम्भरायै सर्वविद्याभरायै ते नमो नमः। जया ललिता पाञ्चाली रमा तन्वै नमो नमः। पद्मावती रमाहंसे सुगुणाज्ञा श्रियै नमः। नमः स्तुता प्रसन्नैवं छन्दयामास सद्वरैः। फलश्रुतिः। श्रीलक्ष्मी उवाच। स्तावका मे भविष्यन्ति श्रेयसो धर्मसंभृताः। विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः। पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसम्पदः। पठनाच्छ्रवणादस्य शत्रुभीतिर्विनश्यति। राजभीतिः कदनानि विनश्यन्ति न संशयः। भुक्तिं मुक्तिं भाग्यवृद्धिमुत्तमां च लभेन्नरः। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी। जगन्माता जीवदात्री नारायणी परमेश्वरी। व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी। पाशाङ्कुशेक्षुकोदण्डपद्ममालालसत्करा। दृष्ट्वा तां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्टुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां। श्रीदेवा ऊचुः। जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे। जय कल्याणनिलये जय सर्वकलात्मिके। जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परमात्मिके। जय नारायणि शान्ते जय श्रीललिते रमे। जय श्री विजये देवीश्वरि श्रीदे जयर्धिदे। नमः सहस्रशीर्षायै सहस्राननलोचने। नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते। अणोरणुतरे लक्ष्मी महतोऽपि महीयसी। अतलं ते स्मृतौ पादौ वितलं जानुनी तव। रसातलं कटिस्ते च कुक्षिस्थे पृथिवीमता। हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतम्। दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः। मरुतस्तु तवोच्छ्वासा वाचस्ते श्रुतयो मताः। क्रीडा ते लोकरचना सखा ते परमेश्वरः। आहारस्ते सदानन्दो वासस्ते हृदयो हरेः। दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते। शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते। धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव। यमाश्च नियमाश्चापि करपादनखास्तव। स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ। प्राणायामस्तव श्वासो रसना ते सरस्वती। महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव। आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः। हृत्स्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा। इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशङ्करी। नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः। सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः। या ससर्ज विराजं च ततोजं विष्णुमीश्वरं। रुदं तथा सुराग्रयाश्च तस्यै लक्ष्म्यै नमो नमः। त्रिगुणायै निर्गुणायै हारिण्यै ते नमो नमः। यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः। वाग्विभूत्यै गुरुतन्वै महालक्ष्म्यै नमो नमः। कम्भरायै सर्वविद्याभरायै ते नमो नमः। जया ललिता पाञ्चाली रमा तन्वै नमो नमः। पद्मावती रमाहंसे सुगुणाज्ञा श्रियै नमः। नमः स्तुता प्रसन्नैवं छन्दयामास सद्वरैः। फलश्रुतिः। श्रीलक्ष्मी उवाच। स्तावका मे भविष्यन्ति श्रेयसो धर्मसंभृताः। विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः। पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसम्पदः। पठनाच्छ्रवणादस्य शत्रुभीतिर्विनश्यति। राजभीतिः कदनानि विनश्यन्ति न संशयः। भुक्तिं मुक्तिं भाग्यवृद्धिमुत्तमां च लभेन्नरः। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी। जगन्माता जीवदात्री नारायणी परमेश्वरी। व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी। पाशाङ्कुशेक्षुकोदण्डा पद्ममालालसत्करा। दृष्ट्वा तां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्टुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां। श्रीदेवा ऊचुः। जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे। जय कल्याणनिलये जय सर्वकलात्मिके। जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परमात्मिके। जय नारायणि शान्ते जय श्रीललिते रमे। जय श्री विजये देवीश्वरि श्रीदे जयर्धिदे। नमः सहस्रशीर्षायै सहस्राननलोचने। नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते। अणोरणुतरे लक्ष्मी महतोऽपि महीयसी। अतलं ते स्मृतौ पादौ वितलं जानुनी तव। रसातलं कटिस्ते च कुक्षिस्थे पृथिवीमता। हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतम्। दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः। मरुतस्तु तवोच्छ्वासा वाचस्ते श्रुतयो मताः। क्रीडा ते लोकरचना सखा ते परमेश्वरः। आहारस्ते सदानन्दो वासस्ते हृदयो हरेः। दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते। शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते। धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव। यमाश्च नियमाश्चापि करपादनखास्तव। स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ। प्राणायामस्तव श्वासो रसना ते सरस्वती। महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव। आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः। हृत्स्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा। इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशङ्करी। नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः। सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः। या ससर्ज विराजं च ततोजं विष्णुमीश्वरं। रुदं तथा सुराग्रयाश्च तस्यै लक्ष्म्यै नमो नमः। त्रिगुणायै निर्गुणायै हारिण्यै ते नमो नमः। यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः। वाग्विभूत्यै गुरुतन्वै महालक्ष्म्यै नमो नमः। कम्भरायै सर्वविद्याभरायै ते नमो नमः। जया ललिता पाञ्चाली रमा तन्वै नमो नमः। पद्मावती रमाहंसे सुगुणाज्ञा श्रियै नमः। नमः स्तुता प्रसन्नैवं छन्दयामास सद्वरैः। फलश्रुतिः। श्रीलक्ष्मी उवाच। स्तावका मे भविष्यन्ति श्रेयसो धर्मसंभृताः। विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः। पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसम्पदः। पठनाच्छ्रवणादस्य शत्रुभीतिर्विनश्यति। राजभीतिः कदनानि विनश्यन्ति न संशयः। भुक्तिं मुक्तिं भाग्यवृद्धिमुत्तमां च लभेन्नरः। चक्राकारं महत्तेजः तन्मध्ये परमेश्वरी। जगन्माता जीवदात्री नारायणी परमेश्वरी। व्यूहतेजोमयी ब्रह्मानन्दिनी हरिसुन्दरी। पाशाङ्कुशेक्षुकोदण्डा पद्ममालालसत्करा। दृष्ट्वा तां मुमुहुर्देवाः प्रणेमुर्विगतज्वराः। तुष्टुवुः श्रीमहालक्ष्मीं ललितां वैष्णवीं परां। श्रीदेवा ऊचुः। जयलक्ष्मी जगन्मातः जयलक्ष्मी परात्परे। जय कल्याणनिलये जय सर्वकलात्मिके। जय ब्राह्मी महालक्ष्मी ब्रह्मात्मिके परमात्मिके। जय नारायणि शान्ते जय श्रीललिते रमे। जय श्री विजये देवीश्वरि श्रीदे जयर्धिदे। नमः सहस्रशीर्षायै सहस्राननलोचने। नमः सहस्रहस्ताब्ज पादपङ्कजशोभिते। अणोरणुतरे लक्ष्मी महतोऽपि महीयसी। अतलं ते स्मृतौ पादौ वितलं जानुनी तव। रसातलं कटिस्ते च कुक्षिस्थे पृथिवीमता। हृदयं भुवः स्वस्तेस्तु मुखं सत्यं शिरोमतम्। दृशश्चन्द्रार्कदहना दिशः कर्णाभुजः सुराः। मरुतस्तु तवोच्छ्वासा वाचस्ते श्रुतयो मताः। क्रीडा ते लोकरचना सखा ते परमेश्वरः। आहारस्ते सदानन्दो वासस्ते हृदयो हरेः। दृश्यादृश्यस्वरूपाणि रूपाणि भुवनानि ते। शिरोरुहाघनास्ते वै तारकाः कुसुमानि ते। धर्माद्या बाहवस्ते च कालाद्या हेतयस्तव। यमाश्च नियमाश्चापि करपादनखास्तव। स्तनौ स्वाहा स्वधाकारौ सर्वजीवनदुग्धदौ। प्राणायामस्तव श्वासो रसना ते सरस्वती। महीरुहास्तेऽङ्गरुहाः प्रभातं वसनं तव। आदौ दया धर्मपत्नी ससर्ज निखिलाः प्रजाः। हृत्स्था त्वं व्यापिनी लक्ष्मीः मोहिनी त्वं तथा परा। इदानीं दृश्यसे ब्राह्मी नारायणी प्रियशङ्करी। नमस्तस्यै महालक्ष्म्यै गजमुख्यै नमो नमः। सर्वशक्त्यै सर्वधात्र्यै महालक्ष्म्यै नमो नमः। या ससर्ज विराजं च ततोजं विष्णुमीश्वरं। रुदं तथा सुराग्रयाश्च तस्यै लक्ष्म्यै नमो नमः। त्रिगुणायै निर्गुणायै हारिण्यै ते नमो नमः। यन्त्रतन्त्रात्मिकायै ते जगन्मात्रे नमो नमः। वाग्विभूत्यै गुरुतन्वै महालक्ष्म्यै नमो नमः। कम्भरायै सर्वविद्याभरायै ते नमो नमः। जया ललिता पाञ्चाली रमा तन्वै नमो नमः। पद्मावती रमाहंसे सुगुणाज्ञा श्रियै नमः। नमः स्तुता प्रसन्नैवं छन्दयामास सद्वरैः। फलश्रुतिः। श्रीलक्ष्मी उवाच। स्तावका मे भविष्यन्ति श्रेयसो धर्मसंभृताः। विद्याविनयसम्पन्ना निरोगा दीर्घजीविनः। पुत्रमित्रकलत्राढ्या भविष्यन्ति सुसम्पदः। पठनाच्छ्रवणादस्य शत्रुभीतिर्विनश्यति। राजभीतिः कदनानि विनश्यन्ति न संशयः। भुक्तिं मुक्तिं भाग्यवृद्धिमुत्तमां च लभेन्नरः। भुक्तिं मुक्तिं भाग्यवृद्धिमुत्तमां च लभेन्नरः। श्रीलक्ष्मीनारायणसंहितायां देवसङ्घकृता श्रीमहालक्ष्मी ललिता स्तोत्रं संपूर्णम्। प्रिय दर्शकों, इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को ज़्यादा से ज़्यादा सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। आगामी वीडियो की सूचना पाने के लिए बेल आइकन के बटन को अवश्य दबाएं। मिलते हैं अगले वीडियो में। हर हर महादेव।